पुरत्सहस्रारशिखाति तीव्रं सुदर्शनं भास्करकोटितुल्यम् सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीम् वैकुण्ठवामाग्रकराग्रमृष्टाम् गदां सदाहं शरणं प्रपद्ये यज्ञानिनादश्रवणात् सुराणाम् चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः साङ्गं सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धसारम् तं नन्दकं नाम हरेः प्रदीप्तम् खड्गं सदाहं शरणं प्रपद्ये इमं हरेः पञ्चमहायुधानां स्तवं पठेद्योऽनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु पठेद्विदं स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्खं गदखड्गसाङ्गिनं पीताम्बरं कौस्तुभवत्सलाञ्छितम् श्रिया समेतोज्ज्वलशोभिताङ्गम् विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः